श्री हनुमद्स्तोत्रम् यन्त्रोद्धारक हनुमद्स्तोत्रम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं
व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थ यतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं षण्मासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं
सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निर्यं ध्रुवं नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीतवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गामबोधितरङ्गस्य वातेन परिशोभिते नानादेशागतः सिद्धि सेव्यमानं नृपोत्तमे धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छिते लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं
यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा ममास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोति यत्र संदेहं स याति निर्यं ध्रुवम् इति श्री व्यासतीर्थ विरचितं श्री हनुमति स्तोत्रम् सम्पूर्णम्।